CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 49। चतुर्थः पाठः। अहं प्रातः उत्तिष्ठामि। नमो नमः। मम नाम सन्दीपः। अहं मम दिनचर्यां वदामि। नमो नमः। मम नाम खुशी। अहम् अपि मम दिनचर्यां वदामि। चित्रे एका बालिका अस्ति। सा प्रातःकाले उत्तिष्ठति। बालिका: अहं प्रतिदिनं प्रातः 5 वादने उत्तिष्ठामि। अपरत्र चित्रे एकः बालकः अस्ति। सः भूमिं स्पृशति। बालकः: प्रथमं भूमेः वन्दनं करोमि। मातापितरौ च नमामि। चित्रे बालिका जलं पिबति। ततः उषः पानं करोमि। यत्र कवोष्णं जलं पिबामि। चित्रे एका बालिका स्नानगृहे दन्तधावनं करोति। पृष्ठे घटिका अस्ति। घटिकायां सपाद 5 वादनसमयः अस्ति। अहं सपाद 5 वादने शौचं करोमि। तदनन्तरं मुखप्रक्षालनं दन्तधावनं च करोमि। चित्रे एकः बालकः योगासनं करोति। पृष्ठे घटिकायां 5:30 अस्ति। अहं 5:30 सूर्यनमस्कारं योगासनं च करोमि। चित्रे एकः बालकः पठति। पृष्ठे एका घटिका अस्ति। तत्र समयः अस्ति 6 अहं 6 स्वाध्यायं करोमि। पृष्ठसङ्ख्या 6। चित्रे एकः बालकः स्वच्छताकार्यं करोति। पृष्ठे एका घटिका अस्ति। तत्र 6:30 समयः अस्ति। अहं 6:30 मम परिसरं स्वच्छं करोमि। चित्रे एकः बालकः स्नानं करोति। घटिकायां 7:15 समयः अस्ति। ततः 7:15 स्नानं करोमि। एकं चित्रमस्ति। बालकः अत्र ध्यानं करोति। घटिकायां च 7 समयः अस्ति। अहं 7 प्रार्थनां करोमि। गीतापाठं च करोमि। चित्रे एकः बालकः मातुः पितुः चरणवन्दनां करोति। तदनन्तरं मातुः पितुः च चरणवन्दनं करोमि। चित्रे एका बालिका अस्ति। समक्षं कानिचन खाद्यपदार्थानि सन्ति। बालिका च किञ्चित् खादति। अपरे हस्ते एकः चषकः अपि अस्ति। पृष्ठभागे एका घटिका अस्ति। तत्र समयः सञ्जातः 7:30। अहं 7:30 प्रातराशं करोमि। चित्रे एका बालिका स्वपृष्ठे स्यूतकं धारयित्वा विद्यालयं गच्छति। एका घटिका अपि चित्रे अस्ति। तत्र समयः अस्ति 8। पृष्ठसङ्ख्या 61। सङ्ख्या 1 2 3 4 5 6 7 8 9 10 11 12। चित्रे बह्व्यः घटिकाः सन्ति। चित्रे एका हास्यघटिका कार्टून् इति हस्तेन निर्दिशति। इदानीं कः समयः? अत्र विविधः समयः सञ्जातः, यथा 5 6 7 8 सपाद 5 सपाद 6 सपाद 7 सपाद 8 सार्ध 5 सार्ध 6 सार्ध 7 सार्ध 8। पृष्ठसङ्ख्या 62। पादोन 6 पादोन 7 पादोन 8 पादोन 9। वयं शब्दार्थान् जानीमः। तालिका शब्दः अर्थः हिन्दी इंग्लिश मातृभाषया अर्थं लिखन्तु। दिनचर्यां दैनन्दिनकार्यसरणीं दैनिक कार्य डेली रूटीन रिक्तस्थानं वदामि
कथयामि बोल रहा रही हूँ। आई स्पीक रिक्तस्थानम प्रतिदिनम नित्यम हर दिन डेली रिक्तस्थानम। उत्तिष्ठामि जागर्मि जागता जागती हूँ। आई वेक अप ऑब्लिक गेट अप। रिक्तस्थानम भूमेः पृथिव्याः भूमिका ऑफ द अर्थ रिक्तस्थानम। वंदनम नमनम अभिवादन सैल्यूटेशन रिक्तस्थानम। मुख प्रक्षालनम मुख धावनम मुंह धोना फेस वॉश रिक्तस्थानम। तदनंतरम ततः परम उसके पश्चात आफ्टर दैट रिक्तस्थानम। दंतधावनम दंतशोधनम दांतों का मंजन ब्रशिंग टीथ रिक्तस्थानम। योगासनम योगासन क्रिया योगासन योगासना रिक्तस्थानम। स्वाध्यायम स्व अध्ययनम स्वयं अध्ययन सेल्फ स्टडी रिक्तस्थानम। स्नानम शरीर शुद्धि नहाना बात रिक्तस्थानम। श्लोकान छंदोबद्धानि पद्यानि श्लोकों का मेट्रेड वर्सेस रिक्तस्थानम। प्रातराशम कल्याहारम अल्पाहार ब्रेकफास्ट रिक्तस्थानम। विद्यालयम पाठशालाम विद्यालय टू द स्कूल रिक्तस्थानम। गच्छामि यामि जाता जाती हूँ। आई गो रिक्तस्थानम। इदानीम संप्रति अभी नाव रिक्तस्थानम। उषः पानम प्रातः कवोष्णम जलपानम। सुबह गुनगुना जल पीना ड्रिंकिंग वार्म वाटर इन मॉर्निंग रिक्तस्थानम। पृष्ठ संख्या 63। वयम अभ्यासं कुर्मः। 1. पट्टिकातः शिष्टाचारस्य पदानि चित्वा लिखन्तु। कलह मातृप्रेम बन्धुषु प्राणिषु दया सर्वेषु मैत्रीभावः भ्रातृषु भगिनीषु च स्नेहः गुरुवन्दनं पितृभक्तिः प्रीतिः प्रियवचनम् अहिंसा वृद्धसेवा ज्येष्ठेषु आदरः असूया हिंसा समयपालनम् अतिथिसत्कारः कनिष्ठेषु प्रीतिः स्वाभिमानं सत्यकथनं स्वच्छता अहंकारः परस्परद्वेषः परोपकारः सत्पात्रे दानं प्रकृतिरक्षणं। यथा गुरुवन्दनम् 1 2 3 रिक्तस्थानानि आत्मना पूरयन्तु। 2 उदाहरणानुगुणं समयं संख्याभिः लिखन्तु। यथा पादोन सप्तवादनं सार्धदशवादनं दशवादनं सपाद षड्वादनं सार्धचतुर्वादनं पादोन एकादशवादनं। रिक्तस्थानानि आत्मना पूरयन्तु। 3 उदाहरणानुगुणं समयम् अक्षरैः लिखन्तु। यथा 6 षड्वादनं 5:30 9:45 12 6:45 11:30। रिक्तस्थानानि आत्मना पूरयन्तु। पृष्ठ संख्या 64। 4 उदाहरणानुगुणं प्रश्ननिर्माणं कुर्वन्तु। यथा सः सार्धसप्तवादने अध्ययनं करोति। सः कदा अध्ययनं करोति? क सा सपादनववादने विद्यालयं गच्छति। रिक्तस्थानं प्रश्नचिह्नं च। ख सतीशः सार्धद्वादशवादने भोजनं करोति। रिक्तस्थानं प्रश्नचिह्नं च। ग यानं 5 वादने आगच्छति। रिक्तस्थानं प्रश्नचिह्नं च। घ गोपालः 6 वादने गोदोहनं करोति। रिक्तस्थानं प्रश्नचिह्नं च। ङ माता 10 वादने कार्यालयं गच्छति। रिक्तस्थानं प्रश्नचिह्नं च। 5 स्वस्य दिनचर्यां सरलवाक्यैः लिखन्तु। यथा अहं प्रातः 6 वादने उत्तिष्ठामि। 1 2 3 4 5 6 7 8 9 10। रिक्तस्थानानि
आत्मना पूरयन्तु। 6. वाक्येषु शिष्टाचारपदं योजयन्तु। पट्टिका अस्ति। नियमपालनं, सेवां, मैत्रीभावः, साहाय्यं, सत्कारं, दयाभावः। यथा युवकः मातापित्रोः सेवां करोति। क. सा दुर्बलानां रिक्तस्थानं करोति। ख. सर्वेषु प्राणिषु रिक्तस्थानं भवतु। घ. सर्वैः छात्राः पाठशालायाः रिक्तस्थानं कुर्वन्तु। घ. वयं सर्वे अतिथीनां रिक्तस्थानं कुर्मः। ङ. परस्परं छात्रेषु रिक्तस्थानं भवतु। पट्टिकातः पदानि चित्वा रिक्तस्थानानि आत्मना पूरयन्तु। रिपीट। पृष्ठसङ्ख्या 65। योग्यताविस्तरः। भारतीयज्ञानपरम्परायां समयः, घटियन्त्राणि च। प्राचीनभारते जनाः समयनिर्देशार्थं सूर्यस्य गतिं पश्यन्ति स्म। तस्य कृते ते बहुविधस्य विज्ञानस्य आविष्करणं कृतवन्तः। तादृशानि विज्ञानयन्त्राणि सामान्यतः वयं प्रसिद्धेषु देवालयेषु पश्यामः। यथा ओडिशाराज्ये कोणार्कक्षेत्रे विद्यमाने सूर्यमन्दिरे चक्राणि सन्ति। चित्राणि सन्ति। चित्रसङ्ख्या 1 सूर्यमन्दिरं कोणार्कः ओडिशा। चित्रसङ्ख्या 2 सूर्यमन्दिरं कोणार्कः ओडिशा। चित्रसङ्ख्या 3 घटिकायन्त्रं जन्तर्मन्तरं जयपुरम्। चित्रसङ्ख्या 4 मिश्रयन्त्रं जन्तर्मन्तरं देहली। प्रातः स्मरणम्। कराग्रे वसते लक्ष्मीः, करमध्ये सरस्वती, करमूले तु गोविन्दः, प्रभाते करदर्शनम्। भूमिवन्दना। समुद्रवसने देवी, पर्वतस्तनमण्डले, विष्णुपत्नी नमस्तुभ्यं, पादस्पर्शं क्षमस्व मे। परियोजनाकार्यम्। 1. स्फोरकपत्रे घटीनां चित्राणि रचयन्तु। तेषु विविधान् रङ्गान् पूरयन्तु। संस्कृतेन समयं च लिखन्तु। 2. मात्रा पित्रा सह चर्चां कृत्वा स्वस्य दिनचर्यां संस्कृतेन लिखन्तु। 3. शिष्टाचारस्य विषये पञ्चानां श्लोकानां सङ्ग्रहं कुर्वन्तु, स्मरन्तु च। 4. पाठः समाप्तः। शृण्वन्तः आसन् षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चञ्चलकुमारी। ध्वन्याङ्कनं मञ्जुकुमारी। निर्माणसहयोगः कुसुमलता। निर्देशनम् एवं निर्माणं विमलेश चौधरी। एवञ्च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।